पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। पारायणं कुर्मः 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 दोषमस्तु वा महोदय? सर्वेभ्यो नमस्कारः। नमस्कारः। संभाषणं नमस्कारः नमस्कारः महोदय। संभाषणं कुर्मः वा? संभाषणाभ्यासं कुर्मः वा? आगच्छन्तु अभ्यासं कुर्मः। संभाषणाभ्यासं सहस्रनाम पारायणं कुर्मः। संभाषणं करोमि, वयं सर्वे संभाषणं कुर्मः। ललिताभ्यासं ललितापारायणं करोमि, वयं सर्वे ललितापारायणं कुर्मः। एवमेव सुलभमस्ति। महोदय, मम पत्नी सायंकाले 5:00 कण्ठाभरणं धरति, अतः ललितापारायणार्थं देवालयं गच्छति। గురుగారు, దుకాణాన్ని ఏమంటారు? आपणं महोदय। आपणं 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 आपणिकः इत्युक्ते शॉपकीपर, दुकानदारुडु। मम गृहे समस्तमहिलायाम् अद्य सायंकाले 4:00 आभरण्यां क्रीण्यार्थं वाहनस्य दुकानं वाहनस्य वाहने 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 आपणं गमिष्यन्ति। वाहने स्थित्वा आपणं गमिष्यति गमिष्यन्ति। उत्तमं महोदय, चिन्ता नास्ति। बहुवचनम् अस्ति। बहुवचनं न आवश्यकं। मम गृहे आपणं गच्छामि, गमिष्यामि, गतवन्तः, किमपि चिन्ता। वाक्यं मम गृहे समस्तमहिलायां, सो गमिष्यन्ति। महिलायाम् इति एकवचनं वा बहुवचनं वा? महिलायां बहुवचनं, समस्तमहिलायाम्। अस्तु। बुद्धिः सीतायाम् अस्ति, अत्र एकवचनं वा बहुवचनं वा? बुद्धिः सीतायाम् अस्ति, एकवचनं महोदय। एकवचनं। महिलायां बहुवचनं कथम्? ओ,
महिलायाः महिलायाः न चिन्ता नास्ति अत्र परीक्षार्थं गच्छन्तु परीक्षार्थं गच्छति चेत् तत्र एतानि सर्वाणि अधीतुं शक्नुवन्ति अध्ययनं कर्तुं शक्नुवन्ति अतः अत्र तु यावत् सुलभं सम्भाषणार्थं तावदेव वयं पठामः अस्तु अधिकं चिन्तनं मा करोतु कृपया सम्भाषणं कुर्वन्तु महोदय सम्भाषणाभ्यासमेव कुर्वन्तु अधिकं व्याकरणरीत्या चिन्तनं करोति चेत् सम्भाषणं पृष्ठभागे गच्छति महोदय मम दशबन्धुजने प्रातःकाले 5:00 विमानयाने देहलीयां गणतन्त्रदिवसवीक्षणार्थं गच्छन्ति। उत्तमं बहु दीर्घवाक्यं सम्यक् एवमेव आवश्यकं खलु लेखनाभ्यासं I have spent nearly 5 minutes in constructing this sentence. सत्यं चिन्ता नास्ति किन्तु साधु दोषं नास्ति दोषरहितं वाक्यं मध्याह्नकाले 2:00 शीतलपानीयं पिबार्थम् आपणं गच्छामि। अत्र पिबार्थं नास्ति पिबन् पानार्थं पानार्थं पानीयं खलु ओके महोदय वदन्तु मम आरोग्यं सम्यक् नास्ति अतः अहं मम अनुजः गृहम् आगच्छामि। अस्तु अस्तु महोदय अद्य अहं प्रभातकाले 6:00 उत्तिष्ठामि कापी पिबामि तदनन्तरं वृक्षान् जलं ददामि तदनन्तरं स्नानं करोमि पूजां करोमि 9:00 भोजनं पचामि मम पुत्रीं भोजनं परिवेषयामि मम पुत्री भोजनं खादति तदनन्तरं कार्यालयं गच्छति अहं देवालयं गच्छामि तत्र पूजां करोमि ततः आपणिकं गच्छामि घृतं क्रीणामि ततः गृहम् आगच्छामि। उत्तमं किन्तु अत्र दोषद्वयम् उत्तममस्ति महोदय साधु दोषद्वयमेव अस्ति वृक्षान् जलं ददामि इति नास्ति वृक्षस्य कृते जलं ददामि इति वृक्षस्य कृते अनन्तरम् आपणिकम् इति किमपि भवती उक्तवती आपणम् आपणिकं नास्ति महोदय जनवरी मासे संक्रान्तिदिवसे समस्तग्रामे प्रातःकाले हरिदासाः द्वारे द्वारे गच्छन्ति अतः दानं गृह्णन्ति आम् सायंकाले 5:00 मम शुनकं వాకింగ్ అనడానికి ఏమంటారండి అతనం ఓకే అటనం భ్రమణం వదతు సులభం వయం జానీమః భ్రమణం అటనం కృతే తీసుకెళ్ళాను అటనస్య కృతే అనుజస్య కృతే అగ్రజస్య కృతే
पुत्रस्य कृते सीतायाः कृते पुत्र्याः कृते कृते अत्र सम्बन्धम् आवश्यकम् कस्य कृते अटनस्य कृते अटनस्य कृते नो चेत् पुत्रस्य कृते अनुजस्य कृते महोदय अहं श्वः सायंकाले उपरि समस्त सामग्री प्रक्षालनार्थम् अतः स्यूतस्य स्थापयिष्यामि स्थापयस्वामि वा स्थापयिष्यामि स्थापयस्वामि इति पदमस्ति वा स्थापयति स्थापयामि इति अत्र स्थापयामि स्थापयामि तस्य भविष्यत्कालः किम् स्थापयामि स्थापयिष्यति स्थापयिष्यामि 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 मैत्रेयी महोदय वदतु महोदय अटनस्य कृते आनयामि इति आम्। वक्तुं वा किम् आनयति शुनकम् आम्। अत्र अटनस्य कृते न आवश्यकम् अटनार्थम् आनयामि अटनार्थम् आनयामि अत्र दर्शनार्थं देवालयं गच्छामि अटनार्थम् आनयामि मैत्रेय महोदय किं करोति महोदय नमस्कारः महोदय वदतु वदतु अहं गृहकार्यं कृतवान् करोति वा न वा गृहकार्यं करोति महोदय उत्तमम् अस्तु अत्र पदपरिवर्तनाभ्यासमपि करोति वा अहं अहं स्वल्पं कार्यं करोति अहं स्वल्पं कार्यं न जानातु अत्र अहं पदपरिवर्तनाभ्यासं यः ददामि खलु तस्य तत् कृतवान् वा न वा स्वल्पम् अस्ति स्वल्पकार्यं करोमि महोदय रविवासरे प्रातःकाले पञ्चवादने दन्तधावनं करोमि सन्ध्यावन्दनं करोमि उत्तमं दन्तधावनं दन्तधावनं करोमि वादने योगाभ्यासं करोमि उत्तमम् अर्धवादने अष्टवादने स्नानं करोमि अस्तु अनन्तरं पूजां करोमि पादोन नववादने उपाहारं करोमि खादामि अल्पाहारं खादामि पादोन नववादने अल्पाहारं खादामि अस्तु धन्यवादः मम प्रार्थना समयं जातः अहं प्रार्थनां करिष्यामि